ॐ श्री सांब सदाशिवाय नमः। अथ संक्षिप्तरुद्रीपाठः। अथ षडङ्गन्यासः। हरिः ओं मनोजूतिर्जुखतामाजस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञगुंसमिमं दधातु। विश्वे देवासैहमादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतिधेनुमिवायति मुखाशं। जिह्वा इव प्रभयामुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शीर्षे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृतया जातमग्निं। कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वसट। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तां। गुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात्। सम्बाहुभ्यान्दमतिशम्पतत्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट। ॐ मानस्तोकेतनये मानयायुखिमानो गोखुमानो अश्वे खुरीरिखः। मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रत्नाकल्पोज्ज्वलाङ्गं परशुमृगपराभीतिहस्तं प्रसन्नं। पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृतिं वसानं। विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। भगवते श्री सांब सदाशिवाय नमः। हरिः ओं गणानां त्वा गणपतिगुं हवामहे। प्रियाणां त्वा प्रियपतिगुं हवामहे। निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम्। गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा। द्विपदा जाश्च चतुष्पदा स्त्रिपदा जाश्च खट्पदाः। विछन्दा जाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा। सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः। पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरेरथियो नरस्मिन्। यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति। दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः। यत्पूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं। येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः। यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिव जन्मनुख्यानि नीयते। भेषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओं सहस्रशिरिखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं। हुतामृतत्वस्येषानो यदन्नेनातिरोहति। एतावानस्य महिमातो जायांश्च पुरुषः। पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादोर्ध्वौ दैत्पुरुषः पादोषेह भवत्पुनः। ततो विख्वं विक्रामस्सासनानसने अभि। ततो विराड जायत विराजो अधिपुरुषः। स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। तस्मात् यज्ञा सर्वहुतः संभृतं प्रघदाज्यं। पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे। तस्मात् यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे। तस्माद्यजुस्तस्माद्दजायत। तस्मादश्वा जायन्त जे केचो भयादतः। गावोह जग्गिरे तस्मात् जाता जावयः। तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा यजन्त साध्यारिखजश्च जे। यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन्। मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः। ऊरुतदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौः
हौषमवर्तत पदव्याम्भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञन्तन्वानानवदनन् पुरुखं पशुम् यदनेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः नद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टावीदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवाग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् निष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओं मा ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तनवा सन्तमया गिरिशन्ता विचाकसीः जामिखुङ्गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंशुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाण्यं भयः सर्वाश्च जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेडयीमहे असौजो वस्त्रपतिनीलग्रीवो विलोहितः उतैरङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अने सन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मानुश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्ते आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोकेतनये मानयायुखिमानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ मा स्वः ॐ भुवः ॐ भूः हरिः ॐ मा ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूति सदा वृदः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता जरित्रिणां शतं भवाश्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः परजन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुहिताय संजोः सन्नो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो इष्टामयो भुवः
यस्तान ऊर्जे दधातन महेर्णाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोजस्य छयाय जिन्वथ आपो जनजथाचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियानयापौखधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः विष्णप्थेस्थो विष्णोः शूरशि विष्णोर्ध्रुवो शिवैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिशुअधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयासुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवाले भिरेरथियो नरस्मिन् यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्च
किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिन् चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मनुख्याने नीयते भेषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपातो स भूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादोर्ध्वौ दैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा जायन्त जे केचो भयादतः गावो जग्गिरे तस्मात् जाता जावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुखं जातमग्रतः तेन देवाय जन्तसाध्यारिकजश्च जे यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण विखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवधनन् पुरुखं वसुं यदनेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः नद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टावीदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तद्ब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तं निष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओं ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तनवा सन्तमया गिरिशन्ता विचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाण्यं भयः सर्वाश्च जातु धान्यो धराचिः पराशुव असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेडयीमहे असौजो वस्रपति नीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः क्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणमा उत अने सन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौजैखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्ते आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो
महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो वधीः पितरं मोत मातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखि मानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ मा स्वः ॐ भुवः ॐ भूः हरिः ॐ मा ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूति सदा वृदः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता जरित्रिणां शतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवता गुंसन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः परजन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुहिताय संजोः सन्नो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो इष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनजथाचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियानयापौखधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ओम स्वस्ति न इंद्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः विष्णप्थेस्तो विष्णोः शूरशि विष्णोर्ध्रुवो शिवैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते
तमसे अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। ॐ शिवो नाम शिशुअधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। ॐ विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयासुव। ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखाम् एवैनमेतद्वेदानागुंरसेनाभिषिञ्चति। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम्। गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिः ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजा चतुष्पदा त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवालेभिरेरथियो नरस्मिन् यज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति। दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिन् चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिव जन्मनुख्यानि नीयते भेषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातो स भूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्नेनातिरोहति। एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्ध्वौ दैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रघदाज्यं पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा जायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता जावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुखं जातमग्रतः तेन देवाय जन्तसाध्यारिखजश्च जे यत्पुरुखं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौः समवर्तत पदव्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण विखा देवाजज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञन्तन्वानानवधनन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः
सन्ति देवाः नद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टावीदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् निष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओं मा ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तनवा सन्तमया गिरिशन्ता विचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमाहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाण्यं मयः सर्वाश्च जातु धान्यो धराचिः पराशुः असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेडयीमहे असौजो वस्त्रपतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः क्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जाम् जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौजैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्ते आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियासन्नो रुद्ररेरिखः मानस्तो केतनये मानयायुखिमानो गोकुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ मा स्वः ॐ भुवः ॐ भूः हरिः ओं मा ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूति सदा वृदः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता जरित्रिणां शतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः परजन्यो अभिवरिखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुहिताय संजोः सन्नो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो इष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनजथाचनः द्यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्ति
शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियानयापौषधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः सतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्त हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः विष्णप्थेस्थो विष्णोः शूरशि विष्णोर्ध्रुवो शिवैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिशुअधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयासुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति औषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति हरिः ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम् गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दशयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अनुवाले भिरेरथियो नरस्मिन् यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यत्पूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः
यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरसवानिव जन्मनुख्यानि नीयते भेषुभिर्वार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशिरिखा पुरुषः सहस्राक्षः सहस्रपातो स भूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादश्यामृतं दिवि त्रिपादूर्ध्वौ दैत्पुरुषः पादोषेह भवत्पुनः ततो विख्वं विक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्चजे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा जायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता जावयः तं यज्ञं बर्हिः कि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्यारिखजश्चजे यत्पुरुषं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरू तदस्य जद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण विखा देवाजज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इधमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञन्तन्वानानवधनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमानि आसन्न तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः नद्भ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य तुष्टावीदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तद्ब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवासन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तं निष्णन्निखाण मुम्मयि खाण सर्वलोकं मयि खाण हरिः ओं भूः ओं भुवः ओं स्वः ओं नमस्ते रुद्रमन्यवौतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तनवासन्तमया गिरिशन्ता विचाकसीः जामिखुङ्गिरिसन्त हस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसिः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमनाशत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाण्यं भयः सर्वाश्च जातु धान्योधराचिः पराशुः असौजस्ताम्रो वरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेडयीमहे असौजो वस्त्रपतिनीलग्रीवो विलोहितः उतैनङ्गोपादृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः क्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जां जास्यते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिखव आभुरस्य निखङ्गधिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्तु विश्वतः अथौ जैखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते खुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव नमस्ते आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मानयायुखिमानो गोखुमानो असुवे खुरीरिखः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे
ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्रया भुवदूति सदा वृदः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम गुंहिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिगुणः सखीनामविता जरित्रिणां शतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दशे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुंसन्नस्तपतु सूर्यः सन्नः कनिक्रतद्देवः परजन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातहव्या सन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुहिताय संजोः सन्नो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथविनो भवानिक्षरा निवेशनि यच्छानः सर्वसप्रथाः आपो इष्टामयो भुवस्तानौर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनजथाचनः द्यवहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुखा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुखा समीक्षामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आपौखधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरिः ओम स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः विष्णप्थेस्थो विष्णोः शूरशि विष्णोर्ध्रुवो शिवैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नाम शिशुअधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्नयासुव
ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानागुंरसो यस्साम सर्वेखां एवैनमेतद्वेदानागुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टसुशान्तिर्भवतु नमः पार्वतीपतये हर हर महादेव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्री रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रीयतां न मम ओम श्री शाम्ब सदाशिवार्पणमस्तु हर हर महादेव हर हर महादेव हर हर महादेव शंभो श्री हरेश्वर महादेवाय नमः।